श्री परमात्मने नमः। अथ पंचदशोऽध्यायः। श्लोक क्रमांक 13। गामाविश्य च भूतानि गामाविश्य च भूतानि गामाविश्य च भूतानि धारयामि अहमोजसा धारयामि अहमोजसा धारयामि अहमोजसा गामाविश्य च भूतानि धारयामि अहमोजसा गामाविश्य च भूतानि धारयामि अहमोजसा गामाविश्य च भूतानि धारयामि अहमोजसा पुष्णामि चौषधिः सर्वा पुष्णामि चौषधिः सर्वा पुष्णामि च औषधिः सर्वा सोमभूत्वा रसात्मकः सोमभूत्वा रसात्मकः सोमभूत्वा रसात्मकः पुष्णामि च औषधिः सर्वा सोमभूता रसात्मकः पुष्णामि च औषधिः सर्वा सोमभूत्वा रसात्मकः पुष्णामि च औषधः सर्वा सोमभूत्वा रसात्मकः गामाविश्य च भूतानि धारयाम्यहमौषसा पुष्णामि च औषधिः सर्वा सोमभूत्वा रसात्मका गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि च औषधिः सर्वा सोमभूत्वा रसात्मकः गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि च औषधिः सर्वा सोमो भूत्वा रसात्मकः। पृथ्वी चंद्रमा इत्यादी सर्व भगवंताची अपरा प्रकृती आहे, म्हणून हिचे धारक, उत्पादक, पालक, संरक्षक, प्रकाशक सर्वच भगवंत आहेत. भगवंताची शक्ती असल्यामुळे अपरा प्रकृती भगवंताशी अभिन्न आहे. समष्टी शक्तीमध्ये आपला प्रभाव सांगितल्यानंतर आता भगवंत त्या व्यष्टी शक्तीमधला आपला प्रभाव सांगता आहेत पुढे. हरये नमः हरये नमः हरये नमः.